शोभनां वनं ऋषिकाटवीं निर्विशुषु क्रन्दन्तो धावतार्षदा ते पश्यन्तापसून् गोपान् कृष्णरामादयस्तथा जातानुतापान्नभुदुर्भजन्तो गवां गतिं तृणैतत्कुरदच्छिन्नै गोपैः पङ्कैरङ्गवान् मार्गन्मनुगमन् सर्वे निष्ठाजीभ्यावचेतसां नाटभ्यां भ्रष्टरागं च कन्दमार्गं सगोधनं सम्प्राप्य कुशलां शान्तां तस्ते सन्न्यवर्तयम्। ताहूता भगवन् मेघं वीरयागरया स्वनाम्नां निधनं श्रुत्वा पतनेदो परेषदा तथा समन्ताद्वनधूमकेतुर्यदृच्छया भूतभयत्कदमनौकसा समीरिता सारथिनोद्भगुल्मिकौ विलीलनानास्थिरजङ्गमान् महान् तमापतन्तं परितोदवाग्निं गोपाश्च गावा परमीक्ष भीता ऊचोश्च कृष्णं सबलं प्रपन्ना यथा हरिं मृत्युभयार्तिता जना। कृष्ण कृष्ण महावीरा ये रामामिति विक्रमा दावाग्निदयमानात् प्रपन्नास्तु मर्हता।